नारायणसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। नमस्तभाये। वेदान्तदर्शने सर्वदर्शनसामरस्यम् इति विषयमधिकृत्य यथामति किञ्चित् प्रस्तवामि। तत्र साक्षात् विषयं प्रति आगच्छामि। तत्र वेदान्तदर्शनं नाम रूढ्या ब्रह्मसूत्राण्येव। अवयवार्थस्तु वेदानाम् अन्तेषु उपनिषत्सु दर्शनं ब्रह्मसाक्षात्कारलक्षणं यत् सम्यक् दर्शनं प्रथितं तदिति वा इति वक्तुं शक्यते। तथैव वेदानां मंत्र ब्राह्मण आरण्यक उपनिषदात्मकानाम् अंतो निर्णयः। सर्वे वेदा यत्पदमामनन्ति इत्यादि श्रुत्यादि प्रामाण्यात् साक्षात् परंपरया वा जीव ब्रह्मैक्य विषययोः यो निर्णयः स चासौ दर्शनम् अपरोक्षानुभव लक्षणमिति वा वक्तुं शक्यते। तथैव सर्वदर्शन सामरस्यं नाम सर्वाणि यानि बौद्ध चार्वाकादीनि नास्तिक दर्शनानि यानि च न्याय वैशेषिक कापिल मीमांसादीनि तथैव शैव शाक्त वैष्णवादीनि च आस्तिक दर्शनानि तेषां सामरस्यम् इति वा वक्तुं शक्यते। तत्र वेदांत दर्शने एकैकस्थानोपयोगित्वेन व्यवस्थितत्वं सामरस्यम् इति। सर्वेषां दर्शनानां विविध लौकिक वैदिक विषय विज्ञानानां तत्तद्विषयोपेक्षायां वेदांत समधिगम्य निर्विषयाखण्ड ज्ञानात्मत्वेन वा सामरस्यम् इत्यर्थोऽपि भवितुमर्हति। तत्र पूर्वपक्षः ननु एकमपि दर्शनं न दर्शनान्तर सामरस्यम् अर्हति। सर्वदर्शनानामपि जीवस्य श्रेयो निरूपण प्रधान प्रयोजनत्वे सर्वसम्मते सति तस्मिन्नेव परम प्रधाने जीवात्मस्वरूप एव गवाश्वादिवत् परस्परम् अत्यन्तं विरुद्ध स्वभाव प्रतिपादकत्व दर्शनात् वेदांत दर्शने पुनः स्वेतर सर्वदर्शन विमर्शनामेव दृष्टत्वात् न सुतरां तत्र दर्शनान्तर सामरस्यं वक्तुं शक्यते। यतः स चैतन्यः देह एव आत्मेति चार्वाक दर्शनम्। क्षणिक विज्ञानधारैव आत्मेति बौद्ध दर्शनम्। कर्तृत्व भोक्तृत्वादिमान् आत्मेति वैशेषिक नैयायिक मीमांसक दर्शनानि च। चिन्मात्र एव आत्मेति सांख्य योग दर्शने। अद्वितीयाखण्ड ब्रह्म चैतन्यमेव आत्मेति वेदांत दर्शनं च। इत्थञ्च सर्वप्रधाने जीवात्मस्वरूप एव परस्परं विरुद्धं कथयन्ति। किञ्च जगत्कारण निरूपणेपि पृथिव्यादिभूतचतुष्टयमेव नाम पृथिव्यप्तेजो वायवः स्वतन्त्रं भौतिक देहानां कारणं नान्यदिति चार्वाक दर्शनम्। शून्यमेव जगत्कारणमिति बौद्ध दर्शनम्। परमाणुभ्यो जगत्कारणमिति द्विविध तर्कदर्शने नाम न्याय वैशेषिकौ। प्रधानाज्जगदिति द्विविध सांख्य योग दर्शने। ब्रह्मैव जगत्कारणमिति वेदांत दर्शनञ्च इति विगानमेव कुर्वन्ति। अपि च कार्यकारणभाव निरूपणेपि परस्पर वैरुध्यमेव अस्ति दर्शनानाम् आरंभ परिणाम विवर्तवाद प्रक्रियाभिः। किंच सर्वप्रधानत्वेन प्रस्तुते वेदांत दर्शने विविधान्यपि दर्शनान्तराणि साग्रहं खण्डितानि प्रतिषिद्धानि च। सति चैवं कथं तत्र वेदांत दर्शने सर्वदर्शन सामरस्यं सम्पाद्यते भवद्भिः इति चेत् समाधानं शृण्वन्तु भवन्तः। यस्माद् वेदांत दर्शने सर्वाण्यपि दर्शनान्तराणि प्रतिषिद्धानि तस्मादेव कारणात् वेदांत दर्शने सर्वदर्शन सामरस्यं संजाघटतीति नाम संभवतीति ब्रूमः। कथमेतदिति चेत् कुत्राप्यप्रसक्त प्रतिषेधो लोके अप्रसिद्धः किन्तु
प्रसक्तस्यैव यथा पाकार्थम् अग्नेः प्रसक्तावेव पाकानन्तरम् अग्नेः प्रतिषेधः क्रियते तथैव वेदान्तदर्शने यत्र यस्य दर्शनस्य प्रतिषेधः क्रियते तत्र प्राग् दर्शनस्य आवश्यकता वर्तते इति वक्तव्यं भवति। यथा पाकनिष्पत्तेः प्राक् अग्नेरिव तथा च पुत्रभार्यादिषु विकलेषु सकलेषु अहमेव विकलः सकलो वेति यस्य आत्मनि बाह्यधर्माध्यासः प्रसक्तः स एव अध्यारोपलक्षणः सर्वदर्शनवक्तव्यानां प्रतिवक्तव्यभूमिकात्मको भवति। तत्प्रतिषेधार्थम् आदौ न असि त्वं पुत्रभार्यादि बाह्यधर्मः किन्तु स चैतन्यं सर्वदेहमात्रात्मा त्वम् असीति वक्तव्यमेव खलु वेदान्तार्थजिज्ञासुं प्रति। तस्मात् तत्रैव प्रथमकक्ष्यायां तथाविधस्य चार्वाकदर्शनस्य आवश्यकता अस्त्येव। एतदर्थात् अन्नमयकोशात्मदर्शनं भवति। अन्नं ब्रह्मेति जानातु इत्यादि इत्थं ततोपि किञ्चित् विचारकुशलस्य जिज्ञासोः न त्वं देहोऽसि देहस्य त्वया दृश्यमानत्वात् तद्भिन्न एव देहः त्वं तु त्वद्देहस्य देहसम्बन्धिनो जगतश्च यो विज्ञाता सर्वदेहान्तर्गतः दृश्यचलनचित्रवत् क्षणिकविज्ञानधारात्मक इति प्रतिबोधमानम् आवश्यकमेव। तथा च तस्यामेव कक्ष्यायां तथाविधस्य बौद्धदर्शनस्य स्थानमस्त्येव। एतदर्थात् विज्ञानमयकोशात्मदर्शनं भवति। तथाविधं बौद्धदर्शनम् अनुसृत्य स्वबुद्धेः प्राक् किं वा भवेदिति स्वबुद्धिमात्रबलात् परिशोधने कृते सति स्वोत्पत्तेः प्राक् स्वस्य अभावादेव तदा किमप्यस्तीति वक्तुं न शक्यते श्रुतिप्रमाणविधुरत्वात्। तस्मात् न किमप्यस्तीत्येव वक्तव्यं भवेत्। तदेव शून्यवादी बौद्धदर्शनं भवति। तत्र तत्कक्ष्यायां विद्यमानं मुमुक्षुम् उद्धर्तुमेव श्रुतिप्रमाणबलात् वैशेषिकनैयायिकतर्कदर्शनाभ्यां बौद्धविज्ञानानां सुखदुःखादीनाञ्च आधारभूतो नित्यः आत्मेति न शून्य इति निरूपितम्। एतदर्थात् आनन्दमयकोशात्मदर्शनं भवति। तदनु च ततोऽप्यधिकतरविवेककुशलस्य मुमुक्षोः प्रबोधनार्थमेव यद्वेद्यं तत्स्वातिरिक्तं सदैव वेद्यं भवति इति व्याप्तिमनुसृत्य सुखदुःखादिकं वा भवतु तदाश्रयत्वेन तार्किकाभिमत आत्मा वा भवतु वेद्यत्वम् अविशिष्टमेव। किन्तु सुखदुःखादिकं व्यक्तं विज्ञानमयकोशात्मकं तदाश्रयः तार्किकात्मा तु आनन्दमयकोशस्थानीयः अव्यक्तः तदुभयस्यापि यः साक्षी स एव आत्मा इत्यादिना चिन्मात्रमेव आत्मतत्त्वम् इत्यवश्यं बोधनीयमेव खलु। तत्त्वं पद लक्ष्यार्थनिरूपणावसरे तदेवोक्तं सांख्ययोगदर्शनयोः चिन्मात्रमेव आत्मेति। तस्मात् तत्र तत्कक्ष्यायाम् अत्यन्तम् आवश्यकमस्त्येव। सांख्ययोगदर्शनयोः एतदर्थात् उच्चब्रह्मात्मदर्शनं भवति। ब्रह्मपिच्छं प्रतिष्ठा इत्यर्थः। एवमपि तत्र एका कारिका अस्ति। कृपणधीः परिणाममुदीक्षते क्षपितकल्मषधीस्तु विवर्तिताम् इति संक्षेपशारीरकोक्तरीत्या स्वतन्त्रप्रधानादि परिणामवाद अभिरुचिः यावन्मुमुक्षोर्भवति न तावत् अद्वैतात्मनुभूतिः सम्भवति इत्यतः तत्तादृशक्षपितकल्मषत्वसिद्धये पूर्वमीमांसादर्शननिर्णीतिं स्वधर्मानुष्ठानमप्यावश्यकमेव। तदेव तमेतं वेदानां वचनेन इति बृहदारण्यकश्रुतिमनुसृत्य एवमेव वशीकृते मनस्येषां सगुणब्रह्मशीलनात् तदेवाविर्भवेत् साक्षात्
अपेतोपाधि कल्पनम् इति कल्पतरूक्तिमनुसृत्य तत्तज्जीवीय विविध विचित्र संस्कारानुरोधेन स्वस्वाभीष्ट सगुणदेवतोपास्तीनामपि वेदांत दर्शन पर्यवसन्नत्वात् शैव शाक्त वैष्णवादि दर्शनानामपि वेदांत दर्शने क्वचित् स्थानानि सन्त्येव। तत्र पुनः किञ्चित् पूर्वपक्षः वर्तते। यत्तु उक्तं जगत्कारण निरूपणे कार्यकारणभाव निरूपणेऽपि दर्शनानां परस्पर विरोध इति तदेतावता कृतविचारे स्थितमतीनां नाम जीवन्मुक्तानाम् अत्यल्प इति दृष्ट्या सुसमाधेयमेव भवति। तथा हि चार्वाक बौद्ध दर्शनयोः वेद प्रमाण विधुरत्वात् स्वस्वबुद्ध्या पर्यालोचने यज्जगत्कारणमिति प्रतिभायात् तदेवोक्तं भूतचतुष्टयमेव भौतिक जगत्कारणमिति तदेव शून्यमिति च तत्र तत्र तत्कक्ष्यायां तद्युक्तमेव हि उभयतार्किकदर्शनयोः देहातिरिक्तस्य आत्मनः सुखदुःखादि गुणकत्वाङ्गीकारात् आत्मोपाधेः स्थूलदेहमात्रस्य कथं निष्पत्तिः इत्येतदेव तत्र समाधातव्यमस्ति। तथा च तद्दर्शनयोः वेदप्रमाणशालित्वात् तदनुरोधेन अवान्तरप्रलयमनुसृत्य परमाणुभ्यो भूतसूक्ष्मेभ्यः भूतचतुष्टयात्मकं जगदारभ्यते। भौतिकोऽपि देह आत्मोपाधिरिति यावदावश्यकं तावदेव उक्तम् आरम्भवादेन। तत्र नाम तार्किक वादमनुसृत्य तत्र तत्कक्ष्यायां तद्युक्तमेव। सांख्ययोगदर्शनयोः पुनः चिन्मात्रत्वात् आत्मनः तदुपाधेः सुखदुःखादि परिणाम्यन्तःकरणस्य अतीन्द्रियत्वात् परमाणुभ्यः आरभ्यत इति वक्तुम् अशक्यत्वाच्च वेदप्रमाणमनुसृत्य महाप्रलय प्रभृति प्रकृति विकृति परिणाम प्रक्रियया अंतःकरणात्मक जीवोपाधिः निरूपितः। तत्र तदेव खलु आवश्यकं तस्मात् तत्र तद्युक्तमेव हि। मीमांसादर्शने तु कर्तव्य कर्म निर्णय मात्र दृष्ट्या सृष्टि प्रलय प्रसंग एव उपेक्षितः। तत्र वेदांत दर्शने तु तार्किक सांख्य प्रतिपादितयोः स्थूल सूक्ष्म शरीरयोः कारणीभूतस्य आत्मज्ञानस्य कारणदेह संकेतितस्य नान्यः पन्था विद्यते यनाय इत्यादि श्रुत्यादिकमनुसृत्य सम्यक् दर्शनमात्रेणैव निवृत्तिम् अभिधातुं रज्जुसर्प शुक्तिरूप्य स्वप्नगजादि दृष्टान्तैः अज्ञान तत्कार्यजातस्य कृत्स्नस्यापि प्रत्यगभिन्ने ब्रह्मणि अध्यस्थत्वं वक्तव्यमासीत्। अन्ततः विवर्तवाद प्रक्रियया कैवल्य सिद्धये। तत्र विवर्तवादो नाम वस्तुनः स्वस्वरूप अपरित्यागेन स्वस्वरूपान्तरेण मिथ्या प्रतीतिः। यथा रज्जुस्वरूप अपरित्यागेनैव सर्पाकारेण मिथ्या प्रतिभासते। तत्र परिणामवादो नाम वस्तुनः यथार्थत्वं स्वस्वरूपं परित्यज्य स्वस्वरूपान्तर आपत्तिः। यथा दुग्धमेव स्वस्वरूपं परित्यज्य लज्जाकारेण परिणमते इत्यादिना। तस्मात् तत्कार्यजातस्य वक्तव्यम्। अन्ततः विवर्तवाद प्रक्रिया कैवल्य सिद्धये इति। तस्मात् सोपानक्रमेण आरम्भ परिणाम विवर्तवादानाम् आश्रित्य परमाणु प्रधान ब्रह्म कारणवादानामपि साधक मुमुक्षु कक्ष्याभेद कृतायाः व्यवस्थायाः निरुक्तरीत्या संभवात् श्री विद्यारण्य चरणैः बृहद्विवरणे नाम तैत्तिरीय विद्यारण्य भाष्ये एवमेव प्रतिपादितवत्वाच्च न केनापि हेतुना वेदांत दर्शने सर्वदर्शन सामरस्य व्याघातः संभवति इति ध्येयम्। अतएव श्री शंकर भगवत्पादैरपि सर्वदर्शन सामरस्यं वेदांत दर्शने
भग्यन्तरेणाप्युक्तं नाम रीच्यन्तरेण सदाचारे तार्किकाणां तु जीवेशौ वाच्यावेतौ विदुर्बुधाः लक्ष्यौ तु सांख्ययोगाभ्यां वेदान्ते त्वेकता तयोः इति अत्रायं भावः। समस्त वेदांत मूर्धन्यस्य तत्त्वमस्यादि महावाक्य चतुष्टयस्य परमतात्पर्य गोचरीभूतो यस्त्वखण्डार्थभूतः स एव अनाज्य विद्या व्यामोहतमो भास्करः परम प्रशांति स्वरूपस्य मोक्षस्य साक्षात्कारणमिति वेदांत दर्शनस्य परमः सिद्धान्तः। तत्र तादृक् महावाक्यार्थ विचारणे तत्त्वमस्यादि महावाक्यानि तत्र पुरस्तात् तत्त्वं पदवाच्यार्थयोः निरूपणं परस्तात् लक्ष्यार्थयोः निरूपणं अन्ततः उभयसमरस्य अखण्डार्थस्य च निरूपणमिति वेदांत संप्रदायः। तमनुसृत्यैव पुरस्तात् तत्त्वं पदवाच्यार्थौ व्यावहारिक जीवेश्वरौ किञ्चित्यत्व सर्वज्ञत्व लक्षणौ वैशेषिक नैयायिक मीमांसक दर्शनैः त्रिभिः निरूपितौ अथवा सांख्ययोग वेदांत दर्शन त्रितैः निखिल दर्शनैरपि यथा योग्यं निरूपितौ ग्राह्यौ इति तार्किकाणाम् इति बहुवचनेन सूचितम्। तदनु च जहदजहल्लक्षणया जीवेश्वरोपाध्योः निराकरणद्वारा तत्त्वं पद लक्ष्यार्थभूतौ वेदान्तसम्मतौ चिन्मात्रस्वरूपौ जीवेश्वरौ सांख्ययोगदर्शनाभ्यां निरूपितौ इत्युक्तम्। अन्ततः जीवेश्वरोपाधिद्वयात्मक निखिलप्रपञ्चस्यापि मिथ्यात्वेन निराकरणात् घटाकाशमठाकाशयोः महाकाशत्वमिव तत्त्वं पदलक्ष्यार्थयोः अखण्डाद्वितीय चिदात्मत्वम् अधिगम्यते श्री सद्गुरु करुणा कटाक्ष क्षण इति वेदांत महावाक्यार्थ दर्शने इति सर्वदर्शन सामरस्यम् उक्तं श्री शंकर भगवत्पादैः। इत्थं च अन्ततः यदुक्तमादौ सर्वलौकिक विषयदर्शनानां तत्तद्विषयोपेक्षा मात्रादेव अखण्डचिदात्मलक्षणे वेदान्तदर्शने सामरस्यं सम्भवति इति तत्र प्रमाणभूतेन श्री विद्यारण्यवचनेन मधुरेण समाप्यते। यस्मिन् यस्मिन् अस्ति लोके बोधस्तत्तदुपेक्षणे यद्बोधमात्रं तद्ब्रह्मेत्येवं धीः ब्रह्मनिश्चयः इति। अत्र प्रोक्तरीत्या वेदान्त पञ्चदशी मध्ये अस्ति। अत्र प्रोक्तरीत्या यस्मिन् यस्मिन् इति वीप्सावशात् निखिलदृश्यजातस्य वा द्विर्मात्रोक्तेः द्वित्वविवक्षायां तत्त्वं पद वाच्यार्थद्वयात्मक निखिलप्रपञ्चस्य वा वाचारम्भणनयेन वाचारम्भण विकारो नाम ध्येयं वृत्तिके चैव सत्यम् इति छान्दोग्योपनिषत् वाचारम्भणनयेन मिथ्यात्वदृष्ट्या सम्यक् उपेक्षणे तथा उपेक्षितुः मुमुक्षोः स्वस्य अखण्डाद्वितीय प्रत्यगभिन्न ब्रह्मात्व कैवल्य सिद्धिः सद्यः सम्भवति इति वेदांत दर्शने सर्वदर्शन सामरस्यं सर्वदा सर्वथापि सर्वेषां संसिद्धमेवेति इति शम्।